दशकं 91. नारायणाखिलगुरु भगवन् नमस्ते. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा. श्री हरये नमः. श्रीकृष्णत्वत्पदो पासनमभयतमं बद्धमित्यार्थदृष्टेर्मर्त्यस्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव. यत्तावत्त्वत्प्रणीता नियभजनविधि नास्तितो मोहमार्गे तावन्नप्यावृताक्ष स्खलति न गुह चेत् देवदेवाखिलात्मन्. भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यस्वाभर्पयामि. जात्यापि अश्वपाक त्वयि निहितमन कर्म वाकीन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनात् त्वत्पदात् विप्रवर्यः. भीतिर्नाम त्वदीयात् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्या. माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायातिनाथं तं त्वां भक्त्या महत्या सततमनुभजन् नीशभतिं विजह्याम्. भक्तेरुद्भक्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाध्ये पुण्यध्वजां श्रिय इव जगति श्रीमतां सङ्गमेन. तत्सङ्गो देवभूयान् मम खलु सततं तन्मुखाद्दुन्मिषद्भेस् त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपापा. श्रेयो मार्गेषु भक्ता वधिकबहुमतिर्जन्मकर्माणि भूयो गायन् क्षेमाणि नामान् अपि ददुभयतः प्रद्रुतं प्रद्रुतात्मा उद्यदासा कदाचित् गुहचितभिरुधन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृद्यन् नयि कुरु करुणा लोकबाह्यश्चरेयम्. भूतान् एतानि भूतान् मखमपि सकलं पक्षिमत्स्यान् मृगाधीन् मर्त्यान् मित्राणि शत्रू नपि यमितमते त्वन्मयान् यानमानि. त्वत्सेवायामि सिद्ध्येन् मम तव कृपया भक्तिदात्यं विराग त्वत्तत् यस्यावबोधो पि च भुवनपथे यत्नभेदं विनैव. नो मुह्यन् शुदृढाध्यैर्भवसरणिभवैस्त्वन्निलीनाशयद्भात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदाद्धप्रकम्पः. इष्टानिष्टेषु तुष्टि व्यसनविरहितो मायिकद्भावबोधात् ज्योत्स्नाभिस्वन्नकेन्द्रोरधिकशिशिरथो नात्मना सञ्चरेयम्. भूतेष्वेषु त्वदैक्य स्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा पिट्सु भूयादुपेक्षा अर्चायं वा समर्चा कुतुकमुरुधर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि धृतमुपलभते भक्तलोकोत्तमत्वम्। आवृत्य त्वत्स्वरूपं क्षितिजलमरुधा ध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मा बलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्मान् अयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्यवदधि विभो सिद्धयोगी प्रबुद्धः। दुःखान्यालोक्य जन्तु श्वलमुदितविभे कोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथा द्युद्भवद्भक्तिभूमा माया मेनान्तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायां पूर्वरङ्ग पवनपुरपथे नाशया शेषरोगान्। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द।